क्षम्यताम्। आरम्भं करोतु महोदय। वक्रतुंड महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। धन्यवादः महोदय। धन्यवादः। अग्रिमसप्ताहे यद्यपि भवती प्रार्थनाश्लोकान् करोति तदा गुरुर्ब्रह्मा गुरुर्विष्णुः इति अपि करोतु। अस्तु, सर्वे कथं सन्ति? विशलिनी इति मन्ये। सम्यक् अस्मि। भवतः कथम् अस्ति? अहमपि सम्यक् अस्मि, धन्यवादः। अस्तु, यथा वयं दृष्टवन्तः समासानां विषये पदं सुलभमेव भवेत्, परन्तु तस्य अर्थं सर्वदा एवमेव इति वक्तुं न शक्नुमः। किं पदं, कस्य पदस्य विषये वयं चर्चां कृतवन्तः? लोकमोहकं। लोकमोहकं। तत्र वयं दृष्टवन्तः लोकस्य मोहकं वा लोकं मोहकं वा इत्यादि। केवलं पदमस्ति चेत् तस्य अर्थमेवमेव इति निर्धारितरूपेण सर्वदा वक्तुं न शक्नुमः। सन्दर्भमपि द्रष्टव्यम्। परन्तु तत्र एकः संशयः आगच्छति मनसि। वयं कथं जानीमः लोकस्य मोहकं वा लोकं मोहकं वा? तत् उदाहरणरीत्या स्वीकरोतु। किमपि पदं भवेत्, कथं वयं जानीमः निर्धारितरूपेण? नो चेत् सन्दर्भे, किमपि सन्दर्भे किम् अर्थं स्वीकरणीयम् इति वयं कथं जानीमः? कोऽपि जानाति वा? अस्माकं मनसि संशयः अस्ति, आगच्छति। प्रश्नः एव न अवगम्यते महोदय। किञ्चित् एकवारं पुनः वक्तुं शक्यते वा? लोकमोहकम् इति पदमस्ति, तस्य अर्थः लोकं मोहकं वा लोकस्य मोहकं वा लोकेन मोहकं वा इति चिन्तयतु। अस्माकं मनसि संशयः आगच्छति। तस्य निर्धारणं कथं करणीयम्? प्रायः ट्रेडिशन् we know the meaning. तत् एकं मार्गमस्ति। सन्दर्भम् अपि आम्, सन्दर्भानुसारेण अपि वक्तुं किञ्चित् शक्नुमः। परन्तु तदापि यदा कदा न जानीमः, तस्मिन् समये संस्कृतं यः सम्यक् जानाति, नो चेत् शास्त्रं यः कोऽपि सम्यक् जानाति तं प्रष्टव्यं, नो चेत् व्याख्यानं द्रष्टव्यम्। मल्लिनाथः इति एकः प्रसिद्धव्याख्यानकर्ता अस्ति, व्याख्याता अस्ति। सः कालिदास काव्यानां बहु
व्याख्यानं रचितवान्। तत्र यदि वयं पश्यामश्चेत् तत्र प्रतिपदस्य निष्पत्तिः, प्रतिपदस्य न प्रतिपदस्य अर्थं सः लिखितवान्। पदस्य निष्पत्तिः, निष्पत्तिः इत्युक्ते उत्पत्ति उत्पत्ति, कथं पदस्य निर्माणं भवति इति तत्र द्रष्टव्यम्। एवं रीत्या आदिशङ्कराचार्यः अपि भाष्यं लिखितवान् किल, तत्रापि दृष्ट्वा वक्तुं शक्नुमः। अहम् एकम् अन्यमपि मार्गं दर्शयामि। अस्माकं कृते वयं कोश इति एकं जालपुटमस्ति, सर्वं जानाति किल? महोदय। तत्रापि दृष्ट्वा, सर्वदा न, तत्रापि दृष्ट्वा वयं किञ्चित् वक्तुं शक्नुमः। अहं दर्शयामि, एकक्षणम्। अष्टाध्यायी मध्ये अस्ति। अष्टाध्यायी मध्ये अपि प्रायः अस्ति, सत्यम्। अत्र मन्मथ इति अहम् एकं पदं स्वीकृतवान्। तत्र आङ्ग्लभाषायां तु अस्ति एव, परन्तु अग्रे शब्दार्थकौस्तुभ इति एकः कोशः अस्ति। तत्र निष्पत्तिः इति अस्ति। कन्नडभाषायां तस्य अर्थमपि अस्ति, निष्पत्तिः इति अस्ति। तदपि द्रष्टव्यं, नो चेत् शब्दकल्पद्रुमः इत्यपि एकः कोशः अस्ति। अत्र पश्यतु, मनो मथ्नाति विकरोति इति। यः मनसः मथनम् अथवा मन्थनं करोति सः मन्मथः। मन्थनं जानीमः किल? यः मनसः मन्थनं करोति सः मन्मथः इति तत्र दीयते। बहूनि मार्गाणि सन्ति। यदि वयं मल्लिनाथस्य व्याख्यानं पठितुं न अर्हामः, किमित्युक्ते अस्माकं भाषायाः परिमितिः किञ्चित् न्यूनम् अस्ति, तदा कोशमध्ये पश्यन्तु। तत्र सर्वेषां पदानां तु निष्पत्तिः न दीयते, परन्तु शब्दकल्पद्रुम इत्यस्मिन् कोशे एवं रीत्या दीयते। तत् दृष्ट्वा अपि ज्ञातुं शक्नुमः। सर्वदा न, परन्तु यत्र कुत्रापि अस्ति तत्र तं दृष्ट्वा संशयस्य निवारणं कर्तुं शक्नुमः। अग्रे अग्रे मल्लिनाथस्य व्याख्यानं पठनं अपि यदि वयं कुर्मः चेत् भाषायाः वर्धनं भवति। व्याख्याने अस्माकं आङ्ग्लभाषायां तु डिक्शनरी इति पश्यामः चेत् तत्रापि दीयते पदस्य निष्पत्तिः कथं भवति, ग्रीक् भाषायाः रूट् अस्ति वा, लाटिन् भाषायाः रूट् अस्ति वा इति दीयते। परन्तु मल्लिनाथस्य व्याख्याने तु सः एकं श्लोकं चिनोति, श्लोकस्य प्रतिपदस्य अर्थं ददाति। तत्र एव अन्यं पुस्तकं न द्रष्टव्यं। तत्र एव श्लोकस्य अधः भागे एव प्रतिपदस्य अर्थं दीयते, पदस्य निष्पत्तिः कथम् अस्ति, कुत्र कुत्र प्रसिद्धकाव्येषु तस्य उल्लेखनमस्ति,
सर्वं दीयते. So that is another way of learning Sanskritam. Just by going through the Mallinatha Vyakhyana for maybe 10 shlokas, we can expand our vocabulary and we can learn so many things. Sandhiः किं सन्धिकार्यम् अस्ति तत्र इति सर्वम् अस्ति. महोदय, प्रश्नः मल्लिनाथस्य व्याख्यानं कस्मिन् विषये लभ्यते? केवलं एतत् कुमारसम्भवे वा या मेघदूतं तस्मिन् विषये अपि अस्ति. रघुवंशस्य विषये अस्ति वा इति अहं न जानामि. रघुवंशस्य विषये अस्ति। अस्ति रघुवंशस्य विषये अपि अस्ति। मेघदूतस्य विषये अपि अस्ति. सौम्या भगिनी उक्तम्। I think Abhignana Shankutalam also has, I think. How many? It's very, very elaborate, very elaborate. Astu. यथा वयं कृतवन्तः गतसप्ताहे तादृशमेव अद्यापि कुर्मः. किञ्चित् अधिकं ज्ञानमपि प्राप्नुमः. गतसप्ताहे वयं सर्वस्य पदस्य प्रथमाविभक्तिरूपमेव स्वीकृतवन्तः. अद्य किमपि विभक्तिः कापि विभक्तिः अस्ति चेत् तस्य कथं वाक्यरूपेण वक्तव्यम् इत्यपि पश्यामः. पदानां योजनं कथं करणीयम् इत्यपि जानीमः शनैः शनैः. प्रायः अत्र वयं स्थापितवन्तः. अत्र आरम्भं कुर्मः अद्य. रोहिणी महोदय, भवती पठतु. निर्विकारः वयं कृतवन्तः, क्षम्यताम्. अत्र आरम्भं करोतु. कुमारसम्भवम् आसीत्। आसीत् तु पूर्वस्य वाक्यस्य अन्तिमं पदम् अस्ति. ईश्वरः तु पार्वतीं दृष्ट्वा अपि निर्विकारः स्थिरचित्तः च आसीत्. तस्मिन् एव समये दुष्टः राक्षसाधमः तारकः लोकत्रयम् अपि पीडयति स्म. अत्र समस्तपदम् अस्ति वा? राक्षसाधमः तत् समस्तपदमेव. अर्थं किम् अस्ति? सुलभवाक्येन वदतु. राक्षस इव राक्षसाधमः. एकवारं अत्र सन्दर्भमपि पश्यतु. कोऽपि तारकः अस्ति, तस्य विवरणमस्ति राक्षसाधमः. अधमः अधमः इत्युक्ते अधमः इत्युक्ते अधमः दुष्टवान्. राक्षसाधमः. राक्षस यदि आङ्ग्लभाषायां वक्तुम् इच्छति चेत् कथं भवति? विकेट् राक्षस. किं पुनः वदतु? विकेट् राक्षस. एवं वा? द लोएस्ट अमॉन्ग राक्षसास् इति अहं चिन्तयामि. सो एतत् स्वीकरोतु. लोएस्ट अमॉन्ग राक्षसास् इति संस्कृते कथं वक्तुं शक्नुमः? संस्कृते प्रयत्नं करोतु.
अमंग राक्षसास कथम राक्षसेषु राक्षसेषु नो चेत राक्षसानां राक्षसानां राक्षसानाम् अधमः नो चेत राक्षसानां राक्षसेषु अधमः अधमः। अत्र पश्यतु प्रथमं पदमस्ति प्रथमं पदं न राक्षसेषु तत्तु बहुवचनपदमस्ति अधमः इति एकवचनपदमस्ति वाक्यरूपेण किमपि पदं बहुवचने वा द्विवचने वा भवितुम् अर्हति अन्यं पदम् एकवचने भवितुमपि अर्हति so it is not always required that both the padas should be in the same vachana यदा वयं पदानां योजनं कुर्मः तदा सर्वं पदम् एकमेव तेषां वचनम् एकमेव भवेत् इति न राक्षसानाम् अधमः अग्रे अस्ति वा लोकत्रयं त्रयलोकेन त्रीणि लोकेन कोऽपि प्रयत्नं करोति वा त्रयाणां त्रीणि लोकान् एकमेकं वदतु सर्वम् एकवारं न वदतु कृपया त्रयाणां लोकानां समाहारः त्रयाणां लोकानाम् अन्तिमं पदं किम् अस्ति महोदय समाहारः समाहारः इत्युक्ते किम् इत्युक्ते त्रीणि लोकानि सन्ति तान् सर्वान् मिलित्वा तेषां समूहः त्रयाणां लोकानां समूहः so 3 worlds taken together लोकत्रयम् नियमाः सन्ति कथं पदस्य वाक्यरूपेण वक्तव्यमिति नियमाः सन्ति अग्रे अग्रे पश्यामः प्रथमं सुलभवाक्यरूपेण वयं अर्थं वक्तुं प्रयत्नं कुर्मः त्रीणि लोकानि सन्ति तेषां समूहः एकत्रं कृत्वा so 3 worlds taken together लोकत्रयम् इत्यर्थः गोमती महोदय अग्रे पठतु इन्द्रादिदेवताः तस्मात् भीताः अग्रे पठतु वा अत्र समस्तपदम् अस्ति वा इन्द्रादि सामान्यवाक्यम् एव वदतु सामान्यवाक्यम् अहं तु अत्र न महोदय कोऽपि प्रयत्नं कर्तुम् इच्छति इन्द्रादिदेवताः इन्द्रादिदेवताः तत्तु समस्तपदमेव तस्य वाक्यरूपेण कथं वयं वक्तुं शक्नुमः महोदय इन्द्र इत्यादि देवता इन्द्रः अस्ति अन्याः देवताः अपि सन्ति तेषां तान् मिलित्वा इन्द्रादिदेवताः इति अत्र अस्ति तस्य विग्रहवाक्यं कथं
तदेव अहं वक्तुम् इच्छामि। विग्रहवाक्यम् इति किम् अस्ति इति वयं न पठितवन्तः किल। यदा वयं पठामः तदा अहं वदामि। प्रथमं सुलभवाक्यरूपेण एव इन्द्र हम्म। इन्द्र आदि इन्द्रः इन्द्रः इत्यादि देवताः इत्यादि देवताः एवम् एवं तस्मात् भीताः तस्मात् भीताः। तत्र किमपि अन्यं समस्तपदं नास्ति। नास्ति। रुक्मिणी महोदय अग्रे पठतु। प्रपञ्चं रक्षितुम् असमर्थाः च आसन्। असमर्थाः समस्तपदं न समर्थाः असमर्थाः। ये न समर्थाः सन्ति ते असमर्थाः। यदि एकवचनरूपं स्वीकरणीयं चेत् यः समर्थः न अस्ति सः असमर्थः। बहुवचने ये समर्थाः न सन्ति ते असमर्थाः। उत्तमं। राजश्री महोदय। महोदय एकं शङ्का अस्ति। असमर्थः इत्युक्ते तत्र अकारः उपसर्ग इति नास्ति वा? किमर्थं? उत्तमं प्रश्नः। एकः समासः अस्ति, नै प्रभृतयः इति समासः अस्ति। तत्र किं वक्तव्यं, आपोजिट् मीनिङ्ग् ददाति। न किमपि तत्र नियमः अस्ति, यदा कदा न अकारस्य आरम्भं पदस्य आरम्भम् अकारेण भवति इति पश्यामः। सङ्गः असङ्गः इति एव। सङ्गः न असङ्गः। सङ्ग असङ्ग, शुद्ध अशुद्ध। शुद्ध अशुद्ध तत्र सत्यं। विपरीतम् अर्थं यत्र आगच्छति तत्र यदा कदा अकारस्य प्रारम्भे अकारं द्रष्टुं शक्नुमः आरम्भे पदस्य। अग्रे। देवताः एव तारकस्य सेवकाः अभवन्। तत्र समस्तपदं न दृश्यते। नास्ति। अग्रे पठतु। देवाः दुःखिताः सर्वे ब्रह्मलोकम् अगच्छन्। देवाः दुःखिताः सर्वे ब्रह्मलोकं ब्रह्मणः लोकम्। ब्रह्मणः लोकम्। उत्तमम्। देवाः दुःखिताः द्वे पदे एकत्र कर्तुं शक्यते। कथं भवति यदि कुर्मः? दुःखितदेवाः सर्वे ब्रह्मलोकम् अगच्छन्। उत्तमं, कर्तुं शक्नुमः। दुःखितदेवाः। उत्तमम्। अस्तु, हर्ष महोदय। आम्, तत्र भक्त्या ब्रह्मदेवस्य स्तुतिम् अकुर्वन्। अत्र पदं योजनं कर्तुं शक्नुमः वा? पदानां योजनं। ब्रह्मदेवस्तुतिं। ब्रह्मदेवस्य स्तुति, ब्रह्मदेवस्तुति तं। सो अत्र पश्यतु, एकक्षणम्। अत्र
ब्रह्मदेवस्य स्तुतिम् इति तस्य विभक्तिः कः का विभक्तिः षष्ठी and द्वितीया द्वितीया विभक्तिः अत्र अस्ति यदि वयं पदानां योजनं कर्तुम् इच्छामः चेत् प्रथमं ब्रह्मदेव एकस्य पदस्य किं प्रातिपदिकं। स्वीकरणीयं प्रातिपदिकमेव प्रातिपदिकं स्वीकरणीयं अत्र साधारणतया स्तुतिः इति भवति तस्य प्रातिपदिकम् अस्ति स्तुति अत्र ब्रह्मदेव इत्यपि समस्तपदमस्ति परन्तु प्रथमं ब्रह्मदेव इति एकमेव पदमिति स्वीकुर्मः प्रथमं पदानां प्रातिपदिकं स्वीकरणीयम् अनन्तरं तेषां योजनं करणीयं योजनं कर्तुं समये किं स्मर्तव्यं सन्धिः कार्यं यदि सन्धिः कर्तुं शक्नुमः चेत् सन्धिः कर्तव्यमेव किमर्थं सन्धि नित्यं तत्र समासे सन्धिकार्यं नित्यमस्ति अतः यदि सन्धिं कर्तुं शक्नुमः चेत् करणीयमेव ब्रह्मदेव इति प्रथमं पदम् इति उच्यते स्तुति इति द्वितीयं पदम् अपि द्वितीयं पदमस्ति प्रथमस्य पदस्य नाम अस्ति पूर्वपदं द्वितीयस्य पदस्य नाम अस्ति उत्तरपदं समासकार्ये पूर्वपदम् उत्तरपदं यथा वयं सन्धिकार्यस्य विषये दृष्टवन्तः पूर्ववर्णः परवर्णः इति वर्णद्वयम् अस्ति एवमेव समासकार्ये पूर्वपदम् उत्तरपदम् अनन्तरं पदानां योजनं करणीयं यदि सन्धिः कर्तुं शक्नुमः चेत् सन्धिः कर्तव्यम् अनन्तरं ब्रह्मदेवस्तुति तस्य लिङ्गं वचनं विभक्तिः किम् इति निर्णयं कथं करणीयं सन्दर्भानुसारेण यदि वयं पदस्य निर्माणं कर्तुम् इच्छामः चेत् बहुवचनरूपं एकमन्यमपि अस्ति विषयं ब्रह्मदेवस्तुति एतत् कीदृशं पदमस्ति प्रातिपदिकम् अस्ति नामपदं न तु क्रियापदं नामपदम् अस्ति सुबन्तं पदं प्रातिपदिकम् अस्ति प्रातिपदिकस्य वयं योजनं करणीयं विभक्ति वचनं लिङ्गम् इति आश्रित्य तस्य अन्तिमं रूपं करणीयम् अत्र प्रायः ब्रह्मदेवस्तुतिः एव भवति अस्तु द्वितीया विभक्ति अस्मिन् सन्दर्भे सत्यम् अहं साधारणतया वदामि सत्यम् अवगतम् प्रश्नः अस्ति वा कथं पदानां योजनं करणीयं कथं पदस्य विभाजनं करणीयम् इति किञ्चित् दृष्टवन्तः बहवः नियमाः सन्ति यदा कदा नकारस्य लोपं भवति महान् इति यदि पूर्वपदम् अस्ति महान् राजा तत्र नकारस्य लोपं भवति महाराजः इति भवति किमर्थं राजन् नकारान्तपदं राजः अकारान्तपदं भवति इत्यपि सर्वम् अग्रे पश्यामः परन्तु प्रथमं कथं करणीयमिति सुलभं पदं स्वीकृत्य पश्यामः अवगतम् अवगतं महोदय प्रश्नाः सन्ति चेत् पृच्छन्तु
रामु महोदय। ततः बृहस्पतिः देवाचार्यः देवतानां दुरवस्थां वर्णयित्वा अहङ्कारी तारकः लोकान् पीडयति। तावदेव। अत्र वदतु, समस्तपदमस्ति वा? देवाचार्यः देवाचार्यः। अर्थं किं भवति? देवानाम् आचार्यः। देवानाम् आचार्यः देवाचार्यः। अत्र किमर्थं देवानाम् आचार्यः, किमर्थं देवस्य आचार्यः किमर्थं नास्ति? नो चेत् देवयोः आचार्यः किमर्थं नास्ति? यदि एवमपि चिन्तयतु, यदि देवस्य आचार्यः अस्ति चेत् समस्तपदं किं भवति? देवस्य देवाचार्यः एव। देवाचार्यः। ओके, एव देवयोः आचार्यः अस्ति चेत् देवाचार्यः देवाचार्यः एव। देवानाम् आचार्यः अस्ति चेदपि देवाचार्यः एव। कथं वक्तुं शक्नुमः? देवस्य आचार्यः वा देवयोः वा देवानां वा? कथं? सन्दर्भमेव। सन्दर्भम् आश्रित्य एव। बृहस्पतेः विषयम् अत्र प्रसङ्गमस्ति। बृहस्पतिः कः इति वयं जानीमः, देवानाम् आचार्यः इति। यदि बृहस्पतिः कः इति वयं न जानीमः, सः कोऽपि वयं न जानीमः कति देवताः सन्ति इति। यदि वयं चिन्तयामः एकः एव देवः अस्ति इति चेत् तस्मिन् समये देवस्य आचार्यः इति प्रायः वयं वदामः। अतः एव अहम् उक्तवान्, सन्दर्भं किञ्चित् संस्कृतेः ज्ञानमपि आवश्यकम्। If a foreigner sees this, probably he may not know there are many devatas. He may not know who Bruhaspati is. So he may do it as Devasya Acharya. Some Deva is there, his Acharya. So, Devasya Acharya, Devayoho Acharya, Devanam Acharya, Trayoho api Deva Acharya eva Samastapadam bhavati. तस्मादेव तदर्थमेव आङ्ग्लभाषायाम् आङ्ग्लभाषायां कृतं वेदस्य अनुवादं सः बहु दुःखास्पदः अस्ति। सत्यं। अतः एव मया पूर्वम् उक्तम्, अत्र कोशे अपि बहवः कोशाः सन्ति। अस्मिन् जालपुटे बहवः कोशाः सन्ति। लैंडमैन इति किमपि अस्ति, श्मिट इति किमपि अस्ति, शब्दार्थकौस्तुभ अस्ति, मोनियर विलियम्स इति अस्ति। एवं सर्वं न स्वीकर्तव्यं। तेषां संस्कृतस्य ज्ञानं प्रायः वयं अस्माकं कथं वदामि, compared to us probably they know very little. So कल्पद्रुम एव शब्दकल्पद्रुम इति प्रामाणिकरूपेण स्वीकरोतु। अत्र यत्र शब्दार्थकौस्तुभ एकः अस्ति, शब्दकल्पद्रुमः इत्यपि अस्ति। निर्धारितरूपेण एवमेव स्वीकरोतु। मोनियर विलियम्स इत्यादि त्यजतु। आरम्भे यदा वयं संस्कृतं सम्यक् न
ज्ञातवन्तः तस्मिन् समये आङ्ग्लभाषायाम् अस्ति मॉनियर विलियम इत्यस्य आङ्ग्लभाषायां सुलभरूपेण अर्थमस्ति तस्मिन् समये साधुः एव परन्तु यथा राममहोदयेन उक्तं तेषां ज्ञानं प्रायः वेदानां वा किमपि विषये रामायणं विषये वा किमपि विषये ज्ञानं किञ्चित् न्यूनमस्ति अतः शब्दकल्पद्रुमा नो चेत् मया द्रष्टव्यं किल मया दर्शितं किल सार्थकौस् शब्दार्थकौस्तुभ इत्यादि एव स्वीकरोतु अस्तु महोदय एकः सन्देहः तत्र पूर्ववाक्ये बृहस्पति इति पदस्यापि एकः समासरूपं भवितुम् अर्हति खलु किं भवति प्रायः बृहत् अधिकं पतिः परन्तु सन्देहे विषये मया न ज्ञातं कथं परिवर्तनं तत्र अभवत् इति दृश्यते बृहत् अधिकं पतिः इति भवितुम् अर्हति इति अहं मन्ये न श्रूयते महोदय सः महोदया सन्धिकार्यस्य विषयं पृच्छति परन्तु तत्र पदद्वयं किम् अस्ति महोदय बृहत् इत्युक्ते महान् एवं समानपदं पतिः इत्युक्ते बृहत् पतिः सत्यं बृहतः वाचः पतिः बृहदारण्यकोपनिषत् परन्तु सकारं मध्ये कथम् आगतवत् इति मया न अवगतं सन्धिकार्यं प्रायः विभिन्नं भवति तत्र बृहतां वाचां पतिः कथं बृहस्पतिः इति भवति अहमपि न जानामि कोऽपि जानाति वा It is sut nipayate. Say there is a niyama. सकारस्य Sut nipatyate. See, that must be a sutra for. प्रायः सकारस्य आगमनमस्ति अत्र अस्तु अहमपि न जानामि पृष्ट्वा वदामि यथा रुक्मिणी महोदयया उक्तं सुट् कारणेन प्रायः सकारस्य आगमम् अस्ति अत्र अतः बृहस्पतिः इत्यस्य सकारस्य आगमनम् अस्ति पूर्वे अष्टाध्यायी मध्ये दर्शव्यम् अतः न दृष्टम् इदानीं न अस्ति वा अस्तु कुत्र दृष्टं महोदय अष्टाध्यायी अस्तु कञ्चन महोदय अद्य अत्र पठतु अत्र आरभ्य महोदय तारकासुरं संहर्तुं सर्वे असमर्थाः वयं दृष्टवन्तः अग्रे पठतु तं हत्वा लोकम् उद्धर्तुं भवन्तः एव समर्थाः इति अवदत् तत्रापि किमपि नास्ति ब्रह्मदेवः अहम् एव पूर्वं वरं दत्त्वा तारकासुरम् अनुगृहीतवान् तत्रापि नास्ति ब्रह्मणः देवः अत्र एकम् अहं वक्तुम् इच्छामि ब्रह्मदेवः अत्र अस्ति किल ब्रह्मदेवः ब्राह्मणदेवः
न महोदय, अहं न जानामि। कोऽपि? ब्रह्म इति देवः। देवः च सः ब्रह्मदेवः। हा, ब्रह्मश्चासौ देवः ब्रह्मदेवः। विग्रहवाक्यम् अग्रे पश्यामः। सामान्यरूपेण किं भवति? देवस्य नाम खलु ब्रह्मः इति देव नाम देव। ब्रह्म ब्रह्म इति देवः। ब्रह्म ब्रह्मः इति देवः। अस्तु। महोदय प्रश्नः ब्रह्मः अस्तु ब्रह्मः इति देवः अस्तु। एतत् अत्र अस्मिन् सन्दर्भे परब्रह्म नास्ति किल? चतुर्मुखब्रह्म। चतुर्मुखब्रह्म जी ब्रह्माजी। इत्युक्ते विभक्तौ तु ब्रह्मौ ब्रह्मः इति आगच्छति वा? तस्य ब्रह्मणि ब्रह्मणि वा? तस्य प्रातिपदिकं किम् अस्ति? ब्रह्म ब्रह्मन् इति अस्ति। तस्य नपुंसकलिङ्गे अपि अस्ति, पुल्लिङ्गे अपि अस्ति। एतत् तु पुल्लिङ्ग अस्ति। ब्रह्मदेवः पुल्लिङ्ग। जानामि। एकक्षणं। पुल्लिङ्गे अपि अस्ति, नपुंसकलिङ्गे अपि अस्ति। नपुंसकलिङ्गे ब्रह्म, ब्रह्मणि, ब्रह्माणि, एतत्तु परब्रह्मविषये अस्ति। पुल्लिङ्गविषये क्षम्यतां, ब्रह्माः न ब्रह्मा, ब्रह्माणौ, मम दोषः। ब्रह्मा, गुरुर्ब्रह्मा इति वदामः किल? गुरुर्ब्रह्मा आकारान्त दीर्घम् अस्ति तत्र। गुरुर्ब्रह्मा, गुरुर्विष्णुः, गुरुदेवो महेश्वरः। तत्र विष्णुः महेश्वरः प्रथमा विभक्तौ अस्ति। एवमेव ब्रह्मा इति अपि प्रथमा विभक्तौ अस्ति। ब्रह्मन् पदस्य पुल्लिङ्ग प्रथमा विभक्ति एकवचनरूपं। तदेव चतुर्मुखब्रह्म। स एव चतुर्मुखब्रह्म। अत्र एकमपि अन्यम् अहं वक्तुम् इच्छामि। अत्र तारकासुरस्य विषये एकं विषयं पश्यतु। वरं ब्रह्मा तं तारकासुरं वरं दत्तवान्। यदि वयं वरं दत्तवान् इति विशेषणत्वरूपेण परिवर्तनं कर्तुम् इच्छामः चेत् कथं कर्तुं शक्नुमः? दत्तवरः। वरं दत्तः। ब्रह्मा वरं दत्तवान्, तारकासुरं वरं दत्तवान्। अतः तारकासुरः दत्तवरः। दत्तवरः इति सामान्यं पदमस्ति संस्कृते, बहुत्र दृश्यते। वरं यः वरं यस्य वरं दीयते, he who has received a vara is dattavarah. That's a very common samasta padam. I just wanted to point it out. That is Tarakasura's Visheshan. सत्यं। ब्रह्मणः विशेषणं न। तारकासुरस्य विशेषणमस्ति दत्तवरः। दत्तवरः। Dattavaraha means he who has given the varam, right? He who has given the varam, na. He who has received the varam, na. Received or given, ba? Dattam means given, na? In Sandarbhe. In the Sandarbhas that I have seen. Dattavaraha Brahma. Ekam vadami. रघुवंश वदतु। वरं दत्तवान्। वरं दत्तवान्।
So we'll see in the next class प्रायः रघुवंशस्य रघुवंशे एकः श्लोकः अस्ति तत्र नन्दिन्याः पुत्रस्य विशेषणमेकम् अस्ति पीतबद्धः so he who has drunk the milk and has been tied पीतबद्धः I know I'm trying to simplify it because so एवं रीत्या एव दत्तवरः इति तारकासुरस्य विशेषणम् इति अहं चिन्तयामि महोदय इतोपि संक्षेपरामायणे आगच्छति पूर्वे दत्तवरा देवी इति कैकेय्याः विषये आगच्छति सत्यं पूर्वे दत्तवरा देवी so there it is referring to the Devi who has been given a vara. स्मरति वा रजश्री महोदय वयं दृष्टवन्तः मालती कक्षायां so it is a little tricky. So is it referring to the giver or is it referring to the receiver? सन्दर्भानुसारेण अनन्तरं दत्तात्रेयः अपि आत्रेयेण दत्तम् इति किल सः दत्तात्रेयः आम् अत्रेः पुत्रः आत्रेयः परन्तु अत्रेः पुत्रः एव दत्तात्रेयः अपि अतः सः अत्रिणा दत्तम् इति अर्थे आगच्छति किल अहं न जानामि अस्तु अत्रिणा दत्तं दत्तात्रेयः अत्रिणा किं दत्तं पुत्रमेव दत्तं तत् अहं न जानामि केवलं सः एव दत्तम् इति अस्तु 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 अतः सुब्रह्मण्यं महोदय अत्र आरभ्य पठतु अस्तु पूर्ववाक्ये तारकासुरमपि एकसमासरूपे एव अस्ति वयं दृष्टवन्तः पूर्वे एव दृष्टवन्तः अस्तु ओके अतः मया तस्य वधः न कर्तव्यः शिवपार्वत्योः पुत्रः एव तं हन्तुं समर्थः शिवपार्वती द्वन्द्व समासः शिवः च पार्वती च शिवः च पार्वती च शिवपार्वती पूर्वस्यां कक्षायां वयं तस्य प्रथमाविभक्तिरूपमेव दृष्टवन्तः इदानीं किञ्चित् अग्रे सरामः अत्र विभक्ति का अस्ति विभक्तिः द्विवचनं षष्ठीविभक्तौ षष्ठी द्विवचनं शिवः पार्वती च इति वयं पूर्वस्यां कक्षायां दृष्टवन्तः शिव पार्वती इति अत्र एव तिष्ठवन्तः इदानीं किञ्चित् अग्रे गच्छामः शिवः च पार्वती च परन्तु that does not give us this padam. This if we stop here it only gives us this padam. To go from here to here. कथं रुक्मिणी महोदय किञ्चित् म्यूट् मध्ये वदतु सुब्रह्मण्यं महोदय तयोः इति मन्ये तयोः So whatever the vibhakti and vachana we see in the samasta padam, you add the tad padas equivalent. Shashti dvivachana for tad is tayoho. Trishulingeshu api tayoho eva asti. So tayoho iti yojaniyam. Shivaha parvati cha tayoho will give us शिवपार्वत्योः अवगतं शिवपार्वती इति पदस्य लिङ्गं कः स्त्रीलिङ्गं
अन्तिमं पदं पार्वती पदस्य, अस्ति okay. किल साधारणतया सर्वदा न साधारणतया उत्तरपदस्य लिङ्गं एव समस्तपदस्य लिङ्गं भवति साधारणतया सर्वदा न अवगतं सर्वेभ्यः अवगतं वा? Everybody with me so far? We are slowly building up things step by step, very, very small increments we are going. Without touching any of the technical definitions or technical concepts, you are slowly building up. शिवपार्वत्योः पुत्रः अस्तु तं हन्तुं समर्थः अतः युयं तपोमग्नस्य ईश्वरस्य चित्तम् उमादेव्याः सौन्दर्येण आकृष्टुं प्रयत्नं कुरुत इति उक्तवान्। तपोमग्नस्य एकसमस्तपदम् अस्ति तत्र। वयं दृष्टवन्तः किम् अस्ति तस्य सप्तमी विभक्ति तपः तपसि मग्नः तपसि मग्नः तपोमग्नः अत्र पदस्य समस्तपदस्य विभक्तिः का षष्ठी विभक्तौ अस्ति पदं षष्ठी एकवचने अस्ति तपसि मग्नः यस्य पूर्वं वयं एवं दृष्टवन्तः तस्य अर्थं तपसि मग्नः इति उक्तवन्तः। इदानीं तपोमग्नः इति पदं नास्ति तपोमग्नस्य तपोमग्नः यस्य सः तपसि मग्न तत्र विभजनं करणाय आवश्यकं न इति मन्ये। कथं करणीयं? तपोमग्नः इति लेखनीयं मम अवगमनम्। अहं किं विग्रहवाक्यं न पृच्छामि साधारणवाक्यं साधारणवाक्येन यदि वक्तव्यं चेत् तपसि मग्नः यः अस्ति तस्य सत्यं यः तपसि मग्नः अस्ति तस्य So we'll look at Vigraha Vakya in the next class. But before that, let's try to understand Katham Asya Artham, Laukika Artham Yata Bhavata Uktam, Laukika Vakyam Katham Asti. Evam Janimah Chet Vigraha Vakyam Nirmatum Sulabhataya Kartum Shaknumah. So everybody with me with this? Yaha Tapasi Magnaha Asti Tasya Tapo Magnasya. परन्तु महोदय तपो इति किमर्थम् अस्ति? तपो तपसि अत्र वयं अत्र तपस् प्लस मग्नः, राइट? तपस्, what is the प्रातिपदिकम for tap? tapas, right? तपस्यैव प्रातिपदिकं तपः इति अहं चिन्तयामि। तपः you have to no we प्रातिपदिकानां योजनं करणीयम्। सन्धिः अस्ति तपसि सा सकारः विसर्गरूपं भवति ततः इट्स् लैक् गुणसन्धि also। सकारस्य विग्रहं भवति वा? किं वदति महोदय? सकारः
विसर्गं भवति इति अहं मन्ये ततः just then there's like a नियमः visargasya there is a ukarah then that is fine परन्तु किमर्थम् अत्र विसर्गः आगच्छति सूत्रः अस्ति महोदय सूत्रमस्ति वा महोदय मनस् अपि तावदेव मनोमग्नः मनो सकारस्य विसर्गः भवति वा न महोदय अहं चिन्तयामि सूत्रमस्ति सकारस्य लोपः भवति अत्र इति परिवर्तनम् आगच्छति इति अहं चिन्तयामि मनोमग्नः अस्तु योजनसमये अपि बहवः नियमाः सन्ति महान् राजा नकारस्य लोपम् एतत् सर्वम् अग्रे पश्यामः शनैः चैत्र महोदय अन्तिमं वाक्यं पठतु कृपया न श्रूयते महोदय चैत्र महोदय क्षम्यतां महोदय म्यूट् मध्ये ईश्वरस्य चित्तम् आकृष्टं मन्मथः एव समर्थः इति इन्द्रः मन्मथं स्मृतवान् एतत् पदं पुनः पठतु आकृष्टुम् ईश्वरस्य चित्तम् आक्रष्टुं मन्मथः एव समर्थः इति इन्द्रः मन्मथं स्मृतवान् आक्रष्टुम् इत्युक्ते आक्रष्टुं तुमुन् प्रत्यय इति अहं मन्ये आकर्षणं कर्तुं तस्मात् एकं प्रसिद्धं नाम अपि अस्ति श्रीकृष्णः यः आकर्षणं करोति अत्र समस्तपदमस्ति वा न इति अहं चिन्तयामि प्रायः न परन्तु अत्र एकं द्रष्टुम् इच्छामि वक्तुम् इच्छामि मन्मथ इति पदमस्ति किञ्चित् वयं दृष्टवन्तः पूर्वं यः मनः मथनाति so that padam also can be explained in a vakya form tasya api vakya rupena lekhitum shaknumah so just because we can write a vigraha vakya so vigraha vakya just means a vakya form of a pada vakya rupena artham vigraha vakyam साधारण अर्थम् अस्ति विग्रहवाक्यम् इत्युक्ते वाक्यरूपेण अर्थम् केवलं विग्रहवाक्यम् अस्ति चेत् तत् पदं समासः न many padas can have vigraha vakya just because we can write a vigraha vakya does not automatically make it a samasa that's the point I want to make avagatam essentially manmatah samasthapadam nasti सत्यं कोशे गत्वा ओहो मनः मथनाति इति विग्रहवाक्यम् अथवा व्युत्पत्तिः अस्ति अतः अहं मन्मथः इति समासः इति वदामि इति अशुद्धम् कथं जानामि महोदय तद्विषये महोदय एकं वदतु
see, Rama is the Pratipadigam for Ramaha. See, the Subhan that become that Prathama Purusha Ekavachanam, it becomes Ramaha. For the Visargasya Agamanam, there's Sutram Asti. Satyam. Satyam. The reverse of that will be the Manas. Astu. Astu. अस्तु अत्र प्रथम स्लैड् समाप्तं द्वितीय स्लैड् प्रति गच्छामः चैत्रा महोदय पठतु कृपया अस्तु महोदय इन्द्रेण स्मृतः मन्मथः इन्द्रसमीपम् आगतवान् अत्र इन्द्रसमीपम् इन्द्रस्य समीपम् अत्र योजनं कर्तुं शक्नुमः वा इन्द्रेण स्मृतः इन्द्रस्मृतः यथा पूर्वं दृष्टवन्तः वरं दत्तवरः एवं इन्द्रस्मृतः he who was remembered by Indra अस्तु प्रशान्त महोदय कथं स्मृतः not called स्मृतः he's just remembered but he didn't call him just by remembering he will come प्रायः पूर्वस्मिन् वाक्ये that's why I'm asking स्मृतवान् अपि तर्थं केवलं मनसा सः तत्र आनीतवान् एव सः आगच्छति मनसा आनीतवान् तत्र महोदय प्रश्नः वर्तते अत्र इन्द्रेण स्मृतः मन्मथः इन्द्रसमीपम् आगतवान् इति यथा अहं चिन्तयन् अस्मि यतः उपेन्द्रम् आगतवान् इति पदं भवति चेत् प्रायः अर्थः भिन्नः जातः अहं जानामि परन्तु उत्तमम् इन्द्रस्य समीपम् अत्र उपेन्द्रः इति प्रायः अशुद्धम् अस्ति उपेन्द्रः इति कोऽपि व्यक्तिः अस्ति उपेन्द्रः विष्णोः नाम आम् वामनस्य नाम so that brings a very good point just because you can make a samasa just because you can make a vigraha vakya we should not automatically do it so indrasya samipam upendram agatavan iti atra ashuddham bhavati sandarbham ashritya eva vaktum shaknumah प्रशांत महोदय तेन सह तस्य पत्नी रतिः अपि आगता अत्र किमपि नास्ति मन्मथः करे धनुः धृतवान् तत् धनुः पुष्पैः निर्मितम् अत्र योजनं कर्तुं शक्नुमः वा पुष्पैः निर्मितम् इत्युक्ते किम् पुष्पैः निर्मितम् आङ्ग्लभाषायामपि वदतु मेकिंग ऑफ द फ्लावर्स पुष्पैः विभक्तिः का विभक्तिः
तृतीया बहुवचन। तृतीया बहुवचनं पुष्पैः निर्मितम् आङ्ग्लभाषायां किं भवति? Made of Made with flowers. flowers, yes. So पुष्पैः निर्मितम् एतत् पदद्वयं योजनं कुर्मः चेत् किं भवति? Can we join these two? पुष्पनिर्मित पुष्पनिर्मितं तद्धनुः पुष्पनिर्मितम्। अत्रापि यदि पुष्पनिर्मितम् इति पदं स्वीकुर्मः चेत् पुष्पेण निर्मितं वा पुष्पैः निर्मितं वा इति केवलं पदं दृष्ट्वा न वक्तुं शक्नुमः। Can be made from one flower also technically. पुष्पनिर्मितम् इति पदम् अस्ति चेत्, परन्तु पुष्पैः निर्मितं बहुवचनं। धन्यवादः। Can that also be pushpadanu nirmitam? I mean pushpadanu धनोः विशेषणम् अस्ति पुष्पनिर्मितं। पुष्पनिर्मितः धनुः। पुष्पनिर्मितम्. So you can join those three that way. पुष्पनिर्मित धनुः। रीटा महोदय अग्रे पठतु। धनुपुष्पं निर्मितं पुष्पधनुः निर्मितं, you can say also. No. Then it means it was made by a pushpadhanu. But here we are talking about the dhanu. The dhanu itself is made from pushpas. पुष्पधनुः अपि शुद्धमेव। पुष्पधनुः means पुष्पैः निर्मितः धनुः। सत्यम्। एवम् अस्ति चेत् सत्यम्। रीटा महोदय। मन्मथः देवेन्द्रं नमस्कृतवान् उक्तवान् च प्रभो किमर्थं मां भवान् स्मृतवान् आज्ञा वदतु इति। मन्मथः देवेन्द्र न महोदय। देवेन्द्रं देवानाम् इन्द्र इन्द्रः इत्युक्ते किम्? इन्द्रः नाम अस्ति, तथा इन्द्र इत्युक्ते राजा अथवा अधिपति। अत्र किम् अस्ति? इन्द्र देवेन्द्र इन्द्र नाम अस्ति महोदय। देवानाम् इन्द्रः तस्मिन् सन्दर्भे राजानः प्रसङ्गः अस्ति वा नाम्नः प्रसङ्गः अस्ति वा? नाम्नः प्रसङ्गः अस्ति। कथं शक्नुमः वक्तुं? So he is the king of the. So Indra is a title. It's a position, right? It is not a name. Anybody can be an Indra. Can become an Indra. अतः देवानाम् इन्द्रः is सुलभतया राजा इति स्वीकरोतु। अतः एव देवेन्द्रः देवानाम् इन्द्रः। यः कोऽपि इन्द्रः भवितुम् अर्हति। इन्द्रः इति एकः एव पुरुषः इति न, यः कोऽपि इन्द्रः भवितुम् अर्हति। देवानाम् इन्द्रः। सर्वे देवाः अपि तस्यैव तदेव। सर्वे देवाः अपि तस्यैव तदेव इत्युक्ते किम्? देवः भवितुं शक्यते। नास्ति। अग्रे पठतु महोदय। देवेन्द्रं नमस्कृतः प्रभो किमर्थम् अत्र अग्रे समासः नास्ति। नेक्स्ट पैराग्राफ। इन्द्रः सन्तुष्टः अभवत्
न सन्तुष्टः अभवत् सन्तुष्टः असन्तुष्टः न सन्तुष्टः अभवत् सः लोककल्याणार्थं हरस्य पार्वत्याः च विवाहः कर्तव्यः अस्ति। अत्र लोककल्याणार्थं तस्य समासपदम् अस्ति। लोकस्य कल्याणार्थं कल्याणार्थं तत्र प्रायः समासः नास्ति महोदय। लोकस्य कल्याणार्थं किमर्थं लोकस्य किमर्थं लोकानां न लोकानामपि भवितुमर्हति। लोकानामपि भवितुमर्हति महोदय। अत्र पदद्वयमस्ति ययोः योजनं कर्तुं शक्नुमः। कल्याण मीन्स लोकस्य देन कल्याणार्थं न अत्र एतत्तु अभवत् अग्रे आम् पदद्वयमस्ति ययोः योजनं कर्तुं शक्नुमः। पार्वत्योः सत्यं हरस्य इति षष्ठी एकवचनं पार्वत्याः षष्ठी एकवचनं योजनेन हरपार्वती इति भवति। षष्ठी विभक्त्यां हरपार्वती इति द्विवचनं पदमस्ति। किमित्युक्ते तत्र पात्रद्वयमस्ति। सो अत्र एकः स्मर्तव्यम्। Just because we did the yojana of Hara and Parvati, we still end up with two people, even though the pada is single. Hara Parvati iti ekameva padam asti. Parantu tatra patra dvayam asti. Even though technically they are one and all that is a different, not that sandarbha, normal sandarbha. I think there is some human being called Hara and some human being called Parvati. Tesham namnam yojanena Hara Parvati iti bhavati, parantu tatra patra dvayam asti. Padam tu ekameva, parantu patra dvayam asti. The reason I am bringing this up is there will be a distinction we'll see later, where the patra becomes one. Patra dvayam asti. Etat smarantu. Hara Parvatyoho uttamam. Avagatam sarvebhyah. Astu. Ramnarayan Mahodaya. हरः तपसि निमग्नः तस्य मनः आकर्षणीयम्। एतयोः वाक्ययोः समस्तपदं न दृश्यते एव। इदं कार्यं त्वया कर्तव्यम् इति उक्तवान्, तत्रापि न दृश्यते। ततः मन्मथः वसन्तेन सह ईश्वरस्य तपोवनं गतवान्। तपोवनं तपोवनम् इत्युक्ते तपोवनं तपः वनं न तपः वनम् अथवा तपोवनम् इत्युक्ते आङ्ग्लभाषायां किम् अस्ति तस्य अर्थः? पुनः एकवारं दर्शयतु महोदय कृपया, सन्दर्भं सम्यक् पश्यामि। ततः मन्मथः वसन्तेन सह ईश्वरस्य तपोवनं गतवान्। अस्तु, यत्र ईश्वरः तपः करोति
तपः इति तपः नाम्ना वने सः अस्ति इति किमर्थं शिवः नाम तु नास्ति किल तत्र वनस्य नाम तप इति नास्ति किल तत्र न अलिगारिकली इति वदामि तादृशं allegorically अपि a place where he is doing tapas, right? तपसः वनम् इति वक्तुं शक्नुमः वा? अस्ति तपसः वनम्। महोदय प्रायः तत्र दानक्रिया भवति तपसे वनं for the purpose of the vanam is for तपसे वनं तपस्य वनम् इत्युक्ते तप इति पदस्य पत्रस्य वनं भवति प्रायः तपसः वनं अस्तु तपसे यदि वदामः चतुर्थी विभक्ति यदि वदामः तपसे वनम् इति तपसार्थम् अशुद्धं भवति शुद्ध शब्दं न ज्ञातं मया परन्तु तपसार्थं वनम् अस्ति एतत् वनं गोमती महोदय भवती वदतु नो चेत् अहं चिन्तयामि तपसार्थं वनं वनं पश्यामः चेत् तपसः वनम् इति अपि शुद्धम् इव दृश्यते किन्तु महोदय उक्तवान् तपसार्थं तपोवनं गतवान् तत्र तपसः वनं actually for tapas will be better than of tapas. So चतुर्थी विभक्ति वा तपसे वनं वा? शारदा महोदय भवत्याः चिन्तनं किम् अस्ति? तदेव अस्तु महोदय तपः इति वनम् इति न आगच्छति वा? तपः इति वनं वनस्य नाम अहं न वदन्तः तपः इति वनं कथं महोदय? So the vanam is tapas va? तपस्येव तत्र वनम् इति very deep meaning. प्रायः यदि दीर्घार्थं पश्यामः चेत् प्रायः भवता उक्तं साधु एव परन्तु अत्र लौकिकार्थमेव अस्ति इति अहं चिन्तयामि। अस्तु एकक्षणं शारदा महोदय प्रथमं वदतु अग्रे राजश्री महोदय वदतु। शारदा महोदय किम् अस्ति? यत्र तपं कर्तुं शक्यते यत्र तपं कर्तुं शक्यते अत्र तपोवनम् इति अहं अस्तु महोदय तदपि साधु एव भूयते। राजश्री महोदय तपस्वीनां वनं for the people who do tapas. Is that what you want to say? न श्रूयते पुनः वदतु। Oh, where tapas is done va? Is that what you're trying to say, Rajashri Mahoday? People who do tapas, their vanam. Their vanam. Tapasvi is somebody who does tapas, their परन्तु अत्र प्रायः परन्तु अत्र सन्दर्भं पश्यतु ईश्वरस्य तपोवनम् इति अस्ति। अस्मिन् सन्दर्भे किम् अस्ति महोदय? तपसः वनं
For the purpose of Ishvara's tapas iti aham chintayami. यत् वने हाँ ईश्वरः तपस् आचरति हाँ यत्र ईश्वरः तपः करोति अस्तु अग्रे मधुमती महोदय भवत्याः एव अस्ति अग्रे पठतु अत्र वसन्तस्य प्रभावेन अकाले अपि वसन्त ऋतुप्रभावः जातः वसन्तस्य प्रभावेन अकाले अपि वसन्त ऋतुप्रभावः जातः वसन्त ऋतुप्रभावः समस्तपदम् but I didn't get the meaning of the sentence. वसन्तस्य प्रभावेन अकाले किमर्थम्? वसन्त ऋतुः इत्युक्ते what is that? Spring. स्प्रिंग तदा किं भवति? पुष्पाणि आगच्छन्ति पक्षिणः कूजन्ति इत्यादि so that is what is seen there iti vakya अकाले इति akale so we yada manmatah vasantena uktam idanim harasya manasah akarshanam karaniyam iti tada eva vasanta rituh agacchati. So whenever Manmatha said, that time only spring happened. Not because it is the spring season, but because Manmatha said spring happened. That is why Akale. Akale is viparita artha. No. Atra Akala ityukte not Kala. Na Kala. Na Kalaha. It is not season. Unseasonal. Naturally, it is not the season. Okay. Unseasonal. अत्र अकालः न कालः अकालः काले अपि वसन्त ऋतुप्रभावः वसन्त ऋतुः वसन्त ऋतवः प्रभावः कति पदानि सन्ति अत्र वसन्त ऋतु itself is a samasthapada and then prabhavah कति पदानि सन्ति त्रीणि पदानि सन्ति यत्र एतावत् पर्यन्तं वयं पदद्वयं दृष्टवन्तः अत्र पदत्रयम् अस्ति यत्र त्रीणि पदानि सन्ति नो चेत् अधिकानि पदानि सन्ति कथं योजनं करणीयम् इत्युक्ते पदद्वयं स्वीकृत्य योजनं करणीयं प्रथमं वसन्त ऋतु इति एकं समस्तपदम् अस्ति so take two padas at a time and then join them till we run out of all the padas. That is how we do the samasa where there are more than two padas. That is the order or that is the sequence. We don't combine all padas at once, two at a time. So Vasanta Rutu iti ekam samasta. Vasanta nama rutuhu. Vasanta nama rutuhu. Uttamam. Vasanta nama rutuhu. Vasanta rutuhu. Anantaram. Vasanta nama Vasanta nama rutuhu. Vasanta rutuhu. Then you can use the samasta. You don't need to again go into it. Vasanta Rutu and I was just thinking of the sixth vibhakti for Rutuhu. Rutoho. Vasanta षष्ठी विभक्ति Rutoho. Sashti vibhakti. एतदेव मया पूर्वमपि उक्तं
यावत्पर्यन्तं भवती केस् फस्ट् सेकेण्ड् वदति तत्पर्यन्तं न स्मरति संस्कृते एव वक्तव्यं विभक्तिः प्रथमविभक्ति षष्ठीविभक्ति you are doing an unnecessary Mहोदय। translation in your mind. You are converting so many conversions. That is why you are struggling. अस्तु वसंत ऋतोः प्रभावः वसंत ऋतोः प्रभावः उत्तमम् अत्र एकः संशयः महोदय वसन्तेन सह इत्युक्ते रत्या सह कदी देवी सह भवतु वसन्तेन एतत् नामं भवति वसंत नाम ऋतुः वसंत ऋतुः न तस्य न तस्य मित्रः वसन्तेन सह ईश्वरस्य तपोवनं गतवान् वसन्तेन सह अस्तु किम् अस्ति अत्र तद् रत्याः कामदेवस्य पत्नी रत्याः अन्यनामः न मन्मथः रतेः पतिः मन्मथः No, what are you trying to say, Mahodaya? That is another name for Rati Devi. Vasantaha. एवं वा शक्यते ते वसन्तेन सह गतवान् अस्तु न वसन्तं पुल्लिङ्गपदमस्ति खलु अत्र वसन्तेन इति वसन्त एकं मन्मथस्य मित्रस्य नाम वसन्तः एवमेव अहमपि चिन्तयामि अग्रे गच्छामः चेत् then it will be vasanta sah okay not necessarily go back to the first time we started studying vibhakti goes with a pada not with a person maya udaharanamapi dattam kim पत्नी तस्य पुल्लिङ्गरूपं किम् अस्ति पति धारा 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 इति पुल्लिङ्गपदमस्ति परन्तु पत्नेः विषये अस्ति तत् पुंसकलिङ्गपदमपि अस्ति किम् अस्ति कलत्रं so you can't say like that न महोदय वसन्ताय खलु वसन्तः नास्ति खलु वसन्ता आकारान्त स्त्रीलिङ्ग maybe I don't know like lata vasanta that is a rule of thumb not guaranteed lakshmihi iti asti but in this story there is a character of a friend of Manmatha called Vasanta. प्रायः रतिः इति न वसन्तः रतिः इति भिन्नम् इति मम अपि चिन्तनम् अस्तु अग्रे अस्य क्रमः महोदय so वसन्तेन सह सवसन्तः सवसन्तः वक्तव्यं सत्यं सत्यं तद्वयं साधारणजीवने अपि द्रष्टुं शक्नुमः किल यत्र कुत्रापि विवाहः भवति तदा सपरिवारसहितम् आगच्छन्तु इति वदन्ति जनाः परिवारेण सह सपरिवारं सलक्ष्मणः इति रामः सलक्ष्मणः लक्ष्मणेन सह वनं गतवान् सलक्ष्मणः रामः वनं गतवान् सत्यम् अस्तु समयः अभवत् सपत्नी सह सपत्नी पत्न्या सह सपत्नी सपत्नी सत्यम् अस्तु अत्र समापयामः मङ्गलश्लोकं कृत्वा समापयामः अग्रे किमपि कोऽपि वक्तुम् इच्छन्ति चेत् अहं किञ्चित् समयम् अत्रैव भवामि
सर्वे म्यूट् मध्ये भवन्तु कृपया। रुक्मिणी महोदय मङ्गलश्लोकं करोतु। पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। धन्यवादः महोदय।